व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटलस्य सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्य इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य तृतीयाध्यायस्य तृतीयपादस्य द्वितीयान्निकस्य आरम्भः भवति। तत्र प्रथमं सूत्रं वर्तते वर्तमानसामीप्ये वर्तमानद्वा। एतस्य सूत्रस्य किं तात्पर्यम् इति विषये पूर्वं काशिकाग्रन्थं पश्यामः। तत्र समीप शब्दस्य व्याख्या वर्तते समीपमेव सामीप्यम्, अर्थात् समीपस्य भावः सामीप्यम् इति नास्ति, अपितु समीप शब्दात् स्वार्थे शय प्रत्ययः वर्तते। तेन समीपमेव सामीप्यम् इति व्याख्या काशिकाकारेण विहिता। शयः स्वार्थिकत्वं ज्ञाप्यते। तो शय प्रत्यय अत्र स्वार्थिकः वर्तते, न तु तत्र भावे वर्तते। कथं किमर्थं ज्ञाप्यते? उच्यते चातुर्वर्ण्यादि सिद्ध्यर्थम्। यथा चातुर्वर्ण्यम् इत्यस्य सिद्धे अत्र शय प्रत्ययः स्वार्थिकः अपि भवति इति ज्ञाप्यते। तेन एतत् सूत्रस्य अर्थः भवति वर्तमान समीपे भूते भविष्यति च वर्तमानात् धातोर् अत्र धातोर्वर्तमानात् वर्तमानवत् प्रत्ययाः विकल्पेन भवन्ति। वर्तमान समीपे भूते भविष्यति च वर्तमानात् धातोः वर्तमानवत् प्रत्ययाः विकल्पेन भवन्ति। वर्तमाने लट् इत्यारभ्य उणादयो बहुलम् इति यावत् वर्तमान काले प्रत्ययाः कथिताः वर्तन्ते ते भूत भविष्यतोर विधीयन्ते। कदा देवदत्त आगतोऽसि, अयं गच्छामि, आगच्छन्तमेव मां विद्धि, अयमागतम्, अयम् आगमम्, एषोऽस्मि आगतः। एते प्रयोगाः वर्तन्ते। कदा देवदत्तः आगतोऽसि अत्र असि इति प्रयोगः वर्तते वर्तमान काले। एवमेव अयम् आगच्छामि, अधुना आगमनं न जातं, किन्तु आगमन समीपकालः वर्तते इति कृत्वा अयम् आगच्छामि, आगच्छन्तमेव मां विद्धि एवं रूपेण प्रयोगः भवति। एवं तत्र भूतकाले अपि तथा प्रयोगः। यथा अयम् अगमम्, एषोऽस्मि आगतः। अत्रापि एषः अहम् आगतः अस्मि, अयम् अहम् अगमम् एवं रूपेण प्रयोगः भूतकाले वर्तमानकाले भवति। एवं भविष्यत्काले कदा देवदत्त
हे देवदत्त कदा गमिष्यसि? एष गच्छामि, आगच्छन्त मे मां विद्धि। एष गमिष्यामि, गन्तास्मि। अत्र एष गमिष्यामि, गन्तास्मि, अत्र एवमेव तत्र गन्तास्मि इत्युक्ते तत्र भविष्यत्कालः वर्तते, किन्तु अत्रापि वर्तमानकालस्य प्रयोगः भवति। वत्करणं सर्वसादृश्यार्थम्, अत्र वत्करणं वर्तमानवत् इति यद् वर्तते, तत्र वर्तमानविषयकं यत् किमपि वर्तते तत्सर्वस्यापि सादृश्यार्थम् अत्र वत्करणं वर्तते। येन विशेषेण वर्तमाने प्रत्ययाः विहिताः प्रकृत्या उपपदोपाधिना वर्तन्ते तथैव अत्रापि भवन्ति। येन विशेषेण वर्तमाने प्रत्ययाः विहिताः भवन्ति, प्रकृत्य उपपदोपाधिना तथैव अत्रापि वर्तमान समीपेपि भवन्ति इत्यर्थः। यथा पवमानः, यजमानः, अलङ्करिष्णुः, एतेपि तथैव वर्तन्ते। प्रश्नः भवति यत्र सामीप्यग्रहणं किम्? सामीप्यग्रहणस्य अत्र आवश्यकता का वर्तते? एतस्य उत्तरं काशिकाकारः वदति, विप्रकर्ष विवक्षायां मा भूत्। कश्चन किंचित दूरे वर्तते, तत्रापि कार्यं न स्यात् इति कृत्वा तथा भवति। यथा तत्र परुदगच्छत् पाटलि पुत्रं वर्षेण गमिष्यति। अत्र सामीप्यं नास्ति इति कृत्वा अथापि तथा न भवेत् इत्यर्थम् अत्र सामीप्यग्रहणं कृतं वर्तते। यो मन्यते गच्छामीति पदं वर्तमान काले एव वर्तते, कालान्तर्गतिस्तु वाक्यात् भवति। यह एवं विचारयति गच्छामि इति पदं वर्तमान काले एव वर्तते, कालांतर ज्ञानं तु वाक्यात् भवति, न च वाक्यगम्यः कालः पदसंस्कारवेलायाम् उपयुज्यते इति कस्यचित् यत् कथनं वर्तते, तस्मिन् विषये अत्र आचार्यः काशिकाकारः वक्ति, तादृशं वाक्यार्थ प्रतिपत्तारं प्रति प्रकरणमिदं नारभ्यते। अर्थात एवं यः विचार्य तस्य कृते एतत् प्रकरणं नास्ति। तस्य कृते तु श्वः करिष्यति, वर्षेण गमिष्यति, एवमेव तस्य कृते तत्र विचारः भवति। एतस्मिन् सूत्रविषये अत्र सामीप्य शब्द विषये किंचित् चिन्तनं वर्तते हरदत्तस्य पदमञ्जर्यां, तद् अवलोकनीयमस्ति किल। अत्र पदमञ्जरीकारः वक्ति, अत्र केचित् व्याचक्षते समीपस्य भावः सामीप्यं भावेश्य वर्तमानस्य सामीप्यं वर्तमानसामीप्यम्। अत्र षष्ठी समासः, वर्तमानस्य भूत भविष्यन्तौ प्रति यत् सामीप्यं तत्र वर्तमानवत् प्रत्यातिदेशो अनर्थका यही वर्तमाने प्रत्ययास्ते समीपभूते तस्मिन् भवन्त्येव। अतो वर्तमानं प्रति भूत भविष्यतोः यत् सामीप्यं तदत्र वर्तमान सामीप्यम् इत्युच्यते। समीपात् समीप द्वारकाच्च वर्तमानस्य सामीप्येन अभिसंबन्धात् समासः न अनुत्पन्नः। यथा देवदत्तस्य गुरुकुलं गुणेन न इति प्रतिषेधोऽपि न भवति, यस्मात् गुणशब्दस्य सम्बन्धशब्दत्वात् गुणाक्षिप्तस्य गुणिना एव समास निषेधः, न च वर्तमानः समीपस्थस्य गुणी भूतभविष्यतो तद्गुणित्वात्। एवं रूपेण कश्चन व्याख्यानं कृतवान्। तद्विषये अत्र आचार्यः हरदत्तः कथयति, तदिदं क्लिष्टं व्याख्यानं।
एतद् व्याख्यानं क्लिष्टं वर्तते। शय निर्देशश्च केवलं गौरवाय स्यात्। अतः एतद् व्याख्यानं तत्र आदरणीयं नास्ति। अतएव अत्र लघुपक्षम् आदाय काशिकाकारेण समीपमेव सामीप्यम् एवं रूपेण स्वार्थे शय प्रत्ययं स्वीकृतवान्। एवं विचारः अत्र काशिका ग्रन्थे पद्मञ्जरी ग्रन्थे च वर्तते। अधुना वयं विचारयामः यत् भाष्ये कीदृशः विचारः। वर्तमान समीपे वर्तमानाद्वा इति सूत्र विषये किंचित प्रारंभे एव कैयटस्य नागेशस्य चापि अत्र व्याख्यानं वर्तते तस्मिन् सूत्र विषये। यथा पूर्वमस्माभिः हरदत्त ग्रन्थः पठितः, स एव ग्रन्थः तत्तात्पर्यकः एव प्रदीपकारस्य विद्यते। प्रदीपकारः अपि तथैव व्याख्याति। पूर्वं तत्र समीपमेव सामीप्यं स्वार्थे शयं वर्णयन्ति एवं रूपेण। अनेन प्रतीयते यत् कैयट तात्पर्यमादायैव काशिकाकारः समीपेव सामीप्यं शयः स्वार्थिकत्वं ज्ञाप्यते इति रूपेण तत्र सुगीयं व्याख्यानं कृतवान् तत्र काशिकाकारः। अन्ये केचन अत्र समीपस्य भावः सामीप्यं वर्तमानसामीप्यं वर्तमानसामीप्यम् इति व्याचक्षते। अत्र प्रश्नः भवति, ननु भूतभविष्यतोः अनेन प्रत्ययानाम् अतिदेशात् तयोरेव सामीप्य संबंधः न वर्तमानस्य इति समास अप्रसंगः इति कश्चन प्रश्नं कृतवान्। तस्य निराकरणम् अत्र वर्तते। अन्ये तु इत्यादिना नैष दोषः पारंपर्येण संबंध सद्भावात्। अथ अस्मिन् पक्षे गुणेन न इति षष्ठी समास प्रतीत कस्मान् न भवति। अत्र केचित् आहुः शौक्ल्यादीनां रूपादि विशेषाणां समास प्रतिषेधः। अत्र तु तथा नास्ति इति कृत्वा शौक्लादीनाम् अत्र स्वरूपं नास्ति इति कृत्वा अत्र प्रतिषेधः न भवति, तेषां ग्रहणं गुणत्वेन भवति। अत्र एतस्य गुणेन इति निषेधः न भवति। अन्ये त्वाहुः अयमेव निर्देशः ज्ञाप्यति अनित्यः समास प्रतिषेधः इत्यपि अत्र भवति। अपरे ब्रुवते गुणशब्दस्य सम्बन्धशब्दत्वात् गुणाक्षिप्तस्य गुणिनः एव समास प्रतिषेधः न च वर्तमानः सामीप्यं गुणी भूतभविष्यतोस्तद्गुणत्वात्। एवं रूपेण अत्र तादृशः व्यवहारः कृतः वर्तते। यद्यपि कैयटः एतेषां समेषां खण्डनं न कृतवान्, केवलम् एतेपि विचाराः भवितुमर्हन्ति इति रीत्या प्रदर्शितवान्। स्वकीयं मतं तु पूर्वमेव समीपमेव सामीप्ये इति स्वार्थे शयं वर्णयन्ति इति रूपेण दत्तवान्। एतद्विषये समास अप्रसंगः इति यः कैयट ग्रन्थः वर्तते, ननु भूत भविष्यतोः अनेन प्रत्ययानाम् अतिदेशात् तयोरेव सामीप्य संबंधः न तु वर्तमानस्य इति समास अप्रसंगः इति विषये कैयटः नागेशभट्टः विचारयति। भूत भविष्यत् निरूपितं वर्तमानस्य यत् सामीप्यं तत्र वर्तमानवत् प्रत्ययादिदेशः अनर्थकः। ये हि वर्तमाने प्रत्ययाः ते समीपभूतेऽपि तस्मिन् सिद्धा एव। अतो वर्तमान निरूपितं भूत भविष्यतोः यत् सामीप्यं तत्र इत्यर्थः स्वीकार्यः एवं रूपेण एतस्य तात्पर्यं वर्णितवान्। तथा च वर्तमानपदेन समास अप्रसंग इति भावः इति तस्य तात्पर्यम् अत्र निरूपितवान्।
अग्रे तत्र यः ग्रन्थः वर्तते यत् अग्रे एवं सामीप्य संबंधः इति विषय। अत्र सामीप्य संबंधः इत्यत्र सामीप्यस्य संबंधः सामीप्य संबंधः इति नास्ति, अपि सामीप्येन संबंधः सामीप्य संबंधः इति तृतीय तत्पुरुषसमासः। सामीप्य निरूपितः संबंधः तृतीयायाः अत्र निरूपितत्वम् अर्थः। सामीप्य निरूपित संबंधः इत्यर्थः। सामीप्येन आश्रयता रूपः साक्षात् संबंधस्तयोरेव इत्यर्थः। एवं पारंपर्येण इति शब्दस्य व्याख्यानम् अत्र कृतं वर्तते। तत्र समीपद्वारा सामीप्येन संबंधः इति भावः प्रतियोगिता संबंधेन अन्वयः, अर्थात वर्तमान काल प्रतियोगिक सामीप्ये इति वर्तमान सामीप्य इति शब्दस्य अर्थः वर्तते। इति केषाञ्चित् मतं। भूतादौ वर्तमान सामीप्ये सति वर्तमान प्रत्ययः इति वाच्योऽर्थः एवं रूपेण व्याख्यानम् एतेषामपि वर्तते। भाष्यकारः अत्र प्रश्नं वदति, वत्करणं किमर्थम्? वर्तमानवद् वा इति यत् वर्तते तत्र वत्करणस्य किं तात्पर्यं, किं प्रयोजनं वर्तते? अग्रे भाष्यकारः समादधाति, वर्तमान सामीप्ये वर्तमाने वा इति यत्युच्यमाने, वर्तमाने ये प्रत्याभिहितः ते वा वर्तमान सामीप्ये धातु मात्रा स्युः इत्यर्थः स्यात्। अर्थात वर्तमान काले येषां प्रत्ययानां विधानं भवति ते विकल्पेन वर्तमान सामीप्ये प्रत्येकं धातोः स्युः इत्यर्थः। वत्करणे पुनः क्रियमाणे तत्र दोषः न भवति। अत्र धातुमात्रात् इति शब्दस्यापि तात्पर्यं कैयटः वक्ति। वर्तमान ग्रहणेन अत्र साहचर्यात् प्रत्ययानां रूप मात्रमेव लक्ष्येत, ततश्च संकरोऽपि स्यात्। यस्माद् वर्तमाने यः प्रत्यभिहितः स विशेषानुपादानात् धात्वन्तरादपि स्यात् इति तात्पर्यं कैयटः आह। अर्थात यस्माद् धातोः वर्तमाने यः प्रत्यभिहितः स विशेषानुपादानात् अन्यस्मात् धातोः अपि भवितुमर्हेत्। यदा तत्र कश्चन प्रत्ययः यः केवलम् एकस्मात् एव धातोः भवति, सः तस्मात् धातोरतु भवत्येव अन्यस्मादपि धातोः स्यात् इति कृत्वा वत्करणं तथा क्रियते एवं रूपेण व्याख्यानं कृतवान्। अग्रे तत्र भाष्यपङ्क्तिः वर्तते, यदि च याभ्यः प्रकृतिभ्यः येन विशेषेण वर्तमाने प्रत्ययाभिहिताः ताभ्यः प्रकृतिभ्यः तेनैव विशेषेण वर्तमान सामीप्ये भवन्ति ततोमि वर्तमानवत् कृताः स्युः। अर्थात यदि च याभ्यः प्रकृतिभ्यः येन विशेषणेन याभ्यः प्रकृतिभ्यः वर्तमाने प्रत्ययाः कथिताः वर्तन्ते, विहिताः वर्तन्ते, ताभ्यः प्रकृतिभ्यः तेनैव विशेषेण वर्तमान सामीप्ये प्रत्ययाः भवन्ति ततोमि वर्तमानवत् कृताः भवन्ति इति तस्य तात्पर्यं वर्तते वत्करणस्य। अथ हि प्रकृतिमात्राद् वा स्युः प्रत्ययमात्रं वा स्यात्। प्रकृतिमात्राद् वा स्युः प्रत्ययमात्रं वा स्यात्। इष्यते तत्र प्रकृतिमात्राद् वा स्युः किन्तु प्रत्ययमात्रं वा स्यात्। नामी वर्तमान वत् कृताः स्युः
इति तस्य तात्पर्यमाह वत्करणस्य प्रयोजनमाह। अग्रे पुनः आक्षेपः भवति इह वर्तमान सामीप्ये वर्तमानवद्वा इत्युक्त्वा लडेव उदाह्रियते। यदि पुनर्वा लड् भवति इत्येचेत। अत्र वर्तमान सामीप्ये वर्तमान वा इत्युक्ते अत्र लड लकारः एव भवति। लडस्य लड एव उदाहरणम् अत्र दत्तं भवति। यदि पुनः लड् भवति यदि पुनः वा लट् भवति इत्युच्यते तर्हि का हानि। विकल्पेन तत्र वर्तमान सामीप्ये विकल्पेन लट् प्रत्ययः भवति। यथा वर्तमाने लट् इति सूत्रम्। अनन्तरं वर्तमान वर्तमानवद्वा इति वर्तते चेत् तर्हि वर्तमान सामीप्ये अत्र वा लट् भवति। वा लट् वर्तमान सामीप्ये वा लट् इति सूत्रस्वरूपं स्यात् तर्हि का हानि। यदि पुनर्वा लट् भवति इत्येव उच्येत। एतस्य तत्र उत्तरं पठति। अतः उत्तरं पठति वर्तमान सामीप्ये वर्तमानवद्वचनं शत्राद्यर्थम्। वर्तमान सामीप्ये वर्तमानवत् इति अत्र वत्करणं यत् वर्तते तद्वर्तमानवद्वचनं यत् क्रियते तस्य मुख्यं प्रयोजनं वर्तते शत्राद्यर्थम्। शत्री शानच अनयोः प्रत्यययोः तत्र विचारार्थं शत्राद्यर्थः अयम् आरम्भः। तेषां विधानार्थम् अयं तत्र आरम्भः वर्तते। एषोऽस्मि पचन्। एषः अहं पचन् अस्मि। अत्रापि शत्रुप्रत्ययो भवति। एषः अहं पचमानः अस्मि इत्येव प्रयोगः भवति। एवं प्रयोजनम् एतस्य वर्तते। एतस्यापि तत्र निरासं करोति भाष्यकारः। नैतदस्ति प्रयोजनं लडादेशौ शत्रुशानचौ। अर्थात् शत्रुशानचोः स्वातन्त्र्येण सत्ता नास्ति। यतो हि एतौ अभिप्रत्ययौ लडादेशौ वर्तेते। यथा तिवादयः लडादेशाः तथैव शत्रुशानचौ अपि भवतः। लटः स्थाने एव एतेषां प्रयोगः वर्तते। अतएव लडादेशौ शत्रुशानचौ। तत्र वा लट् भवति इत्येव सिद्धम्। यदा वा लट् भवति तर्हि तत्र अप्रथमासमानाधिकरण विषये तत्र शत्रुशानचौ भवतः लटः स्थाने वैकल्पिकी प्रवृत्ति अत्र स्यात्। अग्रे तत्र पूर्वः प्रयोजनं निर्दिशति भाष्यकारः। यौ तर्हि लडादेशौ एषः अस्मि पवमानः एषावस्ति एषोऽस्मि यजमानः। यौ तर्हि लडादेशौ एषोऽस्मि पवमानः एषोऽस्मि यजमानः इति तत्र एतत् प्रयोजनं भवितुम् अर्हति। यौ चापि लडादेशौ तावत् प्रयोजयतः। वर्तमान विहितस्य लटः शत्रुशानचौ उच्येते अविशेष विहितश्चायं योगः। केनचित् विशेषेण युक्तः सन् तत्र तथा न पठितः वर्तते इत्यर्थः। अग्रे तत्र कथयति शत्राद्यर्थमिति खल्वप्युच्यते बहवः शत्रादयः। शत्राद्यर्थमुच्यते चेत् बहवः तत्र शत्रादयः सन्ति। यथा एषोऽस्मि अलङ्करिष्णुः एषोऽस्मि प्रजनिष्णुः। एवं रूपेण भाष्यकारस्य व्याख्यानम् अत्र वर्तते। अनेन सिद्ध्यति अत्र सामान्येन यद्य वर्तमान साम्ये वर्तमानद्वा इति सूत्रं वर्तमानवद्वा इति सूत्रम् अत्र वर्तते। किन्तु भाष्यकारः मन्यते यत् वर्तमान साम्ये लडवा इत्युच्यमानेपि तत्र कार्यं स्यात्। वर्तमानवद्वा इत्यस्य कथनस्य आवश्यकता नास्ति इति भाष्यकारः एतस्य तत्र समर्थनं विदधाति। किन्तु सामान्येन यत्र भविष्यति काले
प्रत्ययः शानस् शत्रुशानच प्रत्ययः वर्तते विशेषतः शानच प्रत्ययः करिष्यमाणः पवमानः एवं रूपेण यथा यजमानः इत्यत्र वर्तते। शानन प्रत्ययः यथा वर्तते पुंययोः शान, तो पुंययोः शानन इति प्रत्ययः वर्तमान तत्र भवति। शः शानन प्रत्ययः तथैव ताच्छिल्य वयो वचन शक्तिषु चानश् एवं इंग धार्यादिभ्यः इत्यनेन शन प्रत्ययः एतेषामपि तत्र वर्तमान सामीप्ये विधानं स्यात्। एतदर्थम् अत्र वर्तमानवद्वा इत्यस्य प्रयोजनं वर्तते। एवं रूपेण भाष्यकारः एतस्य वर्तमानवद्वा इत्यस्य समर्थनं विदधाति। अन्यथा वर्तसामीप्ये लड्वा इत्युक्ते एव कार्यं स्यात्, वर्तमानवद्वा इति कथनस्य आवश्यकता न वर्तते। अतः लाघवमपि स्यात्। किन्तु भाष्यकारः कथयति यत् पुंययोः शानन इति सूत्रेण विहितः यः शानन प्रत्ययः ताच्छील वयोवाचन शक्तिषु चानस् इत्यनेन विहितः चानस् प्रत्ययः इंधार्यादिभ्यः इत्यादि सूत्रेण विहितः यः शत्रु प्रत्ययः। एते प्रत्ययाः तत्र तथा स्युः एतदर्थम् इत्थम् उक्तम्। एव रूपेण एतस्य समर्थनं भगवान् भाष्यकारः करोति, अनेन ज्ञायते। अग्रे तावत् सूत्रं वर्तते आशंसायां भूतवच्च। आशंसायां भूतवच्च इति सूत्रस्य तात्पर्यं पूर्वं काशिका दृष्ट्या विचारणीयमस्ति। काशिकाकारः कथयति अत्र वर्तमान सामीप्ये वर्तमानवद्वा इस सूत्रेण वा इत्यस्य अनुवृत्तिर्भवति, किन्तु वर्तमान सामीप्ये इत्यस्य अनुवृत्तिर्न भवति। आशंसनम् आशंसा, आशंसनं भावे अत्र अप्रत्ययः। अप्राप्तस्य प्रियार्थस्य प्राप्तुम इच्छा आशंसा। यत् प्रिय वस्तु अप्राप्तं वर्तते तस्य प्राप्तुः तत्र प्राप्तस्य या इच्छा वर्तते सा एव अत्र आशंसा कथ्यते। अप्राप्तस्य प्रियार्थस्य प्राप्तुम इच्छा आशंसा। तस्याश्च भविष्यत् कालः विषयः। आशंसया भविष्यत् कालः, यतो हि साम्प्रतं न वर्तते तद्वस्तु अग्रे प्राप्यमाणं वर्तते इति कृत्वा अत्र भविष्यत् कालः तस्य विषयः भवति। तत्र भविष्यति काले आशंसायां गम्यमानायां धातोः विकल्पेन भूतवत् प्रत्ययः भवन्ति। अत्र भूतवच्च इति वर्तते, तर्हि वर्तमानवद् इत्यस्यापि अनुवृत्तौ सत्याम् अत्र चकारात् वर्तमानवच्च इत्यर्थोऽपि भवति। अनया रीत्या एतस्य सूत्रस्य तात्पर्यं भवति भविष्यति काले आशंसायां गम्यमानायां धातोः भूतवत् प्रत्ययाः भवन्ति, वर्तमानवद् वा भवन्ति। एवं रूपेण अत्र उदाहरणम् अत्र दत्तं वर्तते। उपाध्यायश्चेदागमत् आगतः आगच्छति आगमिष्यति। उभयश्चेत् आगमत् अत्र भूतकाले तत्र आगमत् इति प्रयोगः, आगतः इत्यप्रयोगः भवति यथा, तथैव आगच्छति आगमिष्यति इत्यपि प्रयोगः भवन्ति। एते व्याकरणम् अध्यगीष्महि एवमपि प्रयोगः भवति। एते व्याकरणम् अधीतवन्तः अधीमहे अध्येष्यामहे इत्यप्रयोगः भवति। अग्रे तत्र विचारः वर्तते सामान्यातिदेशे विशेषानतिदेशात् लट् लिटौ न भवतः। लङ् लिटौ क्षमताम्। सामान्यातिदेशे विशेषानतिदेशः। अत्र सामान्य वर्तमान कालस्य अतिदेशे भूतकालस्य भूतवत् इत्यस्य अतिदेशे ये सामान्य भविष्यत् काले प्रत्ययाः भवन्ति, लकाराः भवन्ति।
ये च सामान्य भूते भवन्ति तेषां विधानं भवति। अर्थात भविष्यत् विषये केवल लिट् लकारस्य प्रयोगः कर्तुं शक्यते एवं भूतकाल विषये केवलं लुङ् लकारस्य प्रयोगं कर्तुं शक्यते, किन्तु अनद्यतन भूतकालस्य विषये लङ् लकारस्य एवं अनद्यतन भविष्यत् विषये तत्र लिट् लकारस्य प्रयोगः न कर्तुं शक्यते एवं रूपेण अत्र विचारः भवति। अनया रीत्या इत्थं ज्ञातव्यं वर्तते यद् विशेषानिर्देशात् तत्र लुट् लकारस्य प्रयोगः न कर्तुं शक्यते। तो लङ् लिटौ न भवतः इत्यत्र लिखितं वर्तते। मन्ये अत्रापि यथा लङ् लिटौ अनयोः प्रतिषेधः वर्तते विशेषानतिदेशत्वस्य असम्भवात्, तथैव लुट् लकारस्य विषयेपि ज्ञानं करणीयम्। आशंसायाम् इति किम्? आगमिष्यति। अत्र आशंसा नास्ति, निश्चयः वर्तते इति कृत्वा अत्र केवलं भविष्यत्काल विषय आदाय इति भविष्यत्काले एतेन सूत्रेण प्रत्ययः भवन्ति इति कृत्वा अत्र आगमिष्यति इति रूपेण प्रयोगः केवलं स्यात्। अत्र किं नामधेयम् अत्र भूतकाल विषयकः प्रयोगः न स्यात् अत्र, यथा एवम् अत्र आगमत् इति प्रयोगः न स्यात्, आगतः इति प्रयोगः न स्यात्, आगच्छति आगमिष्यति इति प्रयोगः स्यात्। एवं रूपेण अत्र आशंसा विषये उक्तं वर्तते। भाष्यकारः अत्र विषये किं विचारयति? आशंसानां भविष्यत् काला एवं आशंसा शब्द से तात्पर्यं वदति। आशंसानां भविष्यत् काल, भविष्यत् काल आशंसा। कैयटः अपि एतस्य तात्पर्यं वदति आशंसा अभिमतार्थवाञ्छा। आशंसा अभिमतार्थवाञ्छा सा वर्तमानापि विषयस्य भविष्यत्वात् भविष्यत् काल इत्युच्यते इति भाष्यतः तात्पर्यमाह। इह चाशंसा अतिदेशस्य विषयभावेन उपात्त। यह च आशंसा अतिदेशस्य विषयभावेन गृहीता वर्तते। आशंसा अत्र आशंसायां विषये आशस्यमान क्रियावचनात् धातोः भूतवत् वर्तमानवच्च प्रत्ययाः भवन्ति इत्यर्थः सम्पद्यते इति कैयटः एतस्य सूत्रस्य तात्पर्यं वदति। पुनः शृण्वन्तु। आशंसायां विषये आशस्यमान क्रियावचनात् धातोः भूतवत् वर्तमानवच्च प्रत्ययाः भवन्ति इति शोभनम् अर्थमाह एतस्य सूत्रस्य कैयटः। अग्रे तत्र वार्तिकं वर्तते। आशंसायां भूतवत् अधिदेशे लङ् लिटोः प्रतिषेधः इति वार्तिकं वर्तते। आशंसायां भूतवत् अतिदेशे लङ् लकारस्य लिट् लकारस्य प्रतिषेधः भवति भूतवत् विषये। अतएव अत्र सामान्यतः तत्र ध्यानं देयम्। आशंसायां भूतवत् अतिदेशे इति उक्तं वर्तते, भविष्यत्वत् देशे इति तु नास्ति। आशंसायां भूतवत् अतिदेशे लङ् लिटोः तत्र प्रतिषेधः वक्तव्यः। न वा अपवादस्य निमित्ताभावात् अनद्यतने हि तयोर्विधानम्। भाष्यकारः तस्य आक्षेपस्य समाधानम् अनेन वार्तिकरीत्या अपि विदधाति। अनया वार्तिकरीत्या न वा अर्थात् एतत् कथनस्य आवश्यकता न वर्तते। अपवादस्य निमित्ताभावात्, अपवादस्य निमित्ताभावात् अनद्यतने हि तयोर्विधानम्। अपवादस्य निमित्ताभाव अनद्यते तयोर्विधानं भवति। अतः अत्र एतस्य प्रवृत्तिर्न भवितुम् न वा वक्तव्यः। किं कारणम्? अपवादस्य निमित्ताभावात् न अपवादस्य निमित्तमस्ति। कथम्? अनद्यतने हि तयोर्विधानं। तयोर्नाम लङ् लिटोः, तयोर्विधानं तत्र अनद्यतने भवति। अतः यस्य भूतमात्रे विधानं भवति तस्य ग्रहणं वर्तते। अनद्यतने हि तौ विधीयेते लङ् लिटौ न चात्र अनद्यतनः कालः विवक्षितः।
कस्तरी भूतकाल सामान्य विवक्षिता अतः भूतकाल सामान्य अतएव तत्रैव प्राप्तिरेव नास्ति प्राप्तौ सत्यां निषेधः यदा प्राप्तिरेव नास्ति तर्हि निषेधस्य आवश्यकता एव न वर्तते इति भाष्यतात्पर्यमस्ति। अग्रे तत्र आक्षेपवार्तिकं वर्तते आशंसा संभावनयोः अविषेतात् तद्विधानस्य अप्राप्तिः आशंसा संभावना इति अविशिष्टौ एतौ अर्थौ अर्थात आशंसा इति संभावना इति अनयोः तत्र समानार्थकत्वम् आशंसा संभावनम् इति अविशिष्टौ एतौ अर्थौ अविशिष्टौ एतौ पर्यायवाचिनो इत्यर्थः आशंसा संभावनयोरविशेषात् तद्विधानस्य अप्राप्तिः तद्विधानस्य तो प्राप्तिरेव नास्ति आशंसायां ये विधीयन्ते ते संभावने प्राप्नुवन्ति ये च संभावने विधीयन्ते ते आशंसायां प्राप्नुवन्ति किं तर्हि उच्यते अप्राप्तिः इति तस्य प्राप्तिरेव नास्ति अप्राप्ति शब्द से किं तात्पर्यं न साधीयः प्राप्तिर्भवति अप्राप्तिर्नाम साधीयः प्राप्तिर्न भवति इष्टा व्यवस्था न प्रकल्पेत इष्टा व्यवस्था न प्रकल्पे न सर्वे सर्वत्र इष्यन्ते यतो सर्वत्र सर्वसमेषां तथा विधानो भवति एतस्य तात्पर्यम् अत्र कैयटः वदति यदि अविशेषः कथं द्वन्द्वनिर्देशः यदि अविशेषः तर्हि समानार्थकयोः द्वन्द्वसमासः न भवति यथा अत्र घटकलशयोः एवं रूपेण न भवति तत्र यतो घट शब्दः कलश शब्दः तत्र तुल्यार्थकौ वर्तेते समाधेतुः अत्र समासः न भवति यदि अविशेषः कथं द्वन्द्वनिर्देशः तदा उच्यते अत्र समानार्थकयोः द्वन्द्वनिषेधः नास्ति अपितु समानानुपूर्विकयोः शब्दयोः समासनिषेधः घट घटौ इति न भवति घटकलशौ इति भवतः तो अतएव कैयटः समादधाति शब्दस्वरूपाभिधेयित्वाददोषः तो शब्दस्वरूप भिन्नः वर्तते इति कृत्वा तथा समासः भवितुमर्हति आशंसा समनायो अर्थभेदाभावात् अविशेषः इत्यर्थः आशंसा आगन अनागत वस्तु वांछा संभावनमपि भावि वस्तुत्प्रेक्षणम् एवं रूपेण संभावना नाम भावि वस्तुत्प्रेक्षण आशंसा नाम अनागत वस्तु वांछा अनया रीत्या अत्र तत्र समानार्थकता भवति प्रश्नः भवति उत्क्षेपणम् इत्यस्य तु भिन्नार्थः भवति तदा उच्यते उत्क्षेपणमिति तदपि इच्छा विशेषः इति नागेशभट्टः उत्क्षेपणम् इत्यस्य तदेव तात्पर्यम् वार्तिकम् अग्रे वर्तते न वा संभावना वैवत्वाद् आशंसायाः अर्थात एवं नास्ति अर्थात संभावना आशंसयोः समानार्थकत्वं नास्ति किं तर्हि अत्र न वा एष दोषः किं कारणं संभावना वैवत्वात् आशंसायाः आशंसा संभावना वैवत्तेन वर्तते संभावना वयवात्मिका आशंसा आशंसानां प्रधारितोऽर्थः अभिनीतश्च अनभिनीतश्च संभावनानां प्रधारितो अर्थः अभिनीत एव अनया रीत्या अत्र भेदः पुनः श्रवन्तु तत्र आशंसा कीदृशी वर्तते संभावना वयव रूपा वर्तते संभावना वैवात्मिका आशंसा आशंसा का वर्तते प्रधारितोऽर्थः यस्य अर्थः प्रधारिता निश्चितीकृता इत्यर्थः इदं मे भूयात् इति मनसा विषयीकृता इत्यर्थः एवं रूपेण आशंसा भवति आशंसा विषयत्वात् आशंसा
शब्देन अत्र उक्तः वर्तते। अत्र आशंसानां प्रधारितोऽर्थः, तत्र अभिनीतश्च अनभिनीतश्च एवं तस्य तात्पर्यं भवति। तत्र प्रधारितोऽर्थः, अत्र संभावनानां प्रधारितोऽर्थः अर्थात अभिनीत एव। अभिनीति शब्दस्य तात्पर्यं वक्ति कैयटः कारणयोग्यतावशात् शक्य प्राप्ति, कारणयोग्यतावशात् शक्य प्राप्ति अभिनीता इत्यर्थः। एवं प्रकारेण उभयोः अर्थभेदः वर्तते। अग्रे तत्र अपरं समाधानमस्य वर्तते, अर्थ असंदेहः वालम अर्थत्वात् संभावनस्य, अथवा अर्थ असंदेह एव पुनः अस्य। अर्थस्य असंदेह भवति, किं कारणम्? अलमर्थत्वात् संभावनस्य। संभावनस्य अलमर्थत्वात् पर्याप्तार्थकत्वात्, संभावने अलम अर्थ्यम गम्यते। अलम नाम पर्याप्तम, अल शब्द अत्र अलम शब्द इत्युक्ते पर्याप्तार्थे वर्तते। आशंसायां पुनः अनालम अर्थ्यम, तत्र अलानम अर्थत्यार्थ तत्र संपूर्णस्य अर्थस्य विषये आशंसा न भवति, संभावना भवितुमर्हति। अर्थासंदेह इत्यत्र अर्थस्य असंदेह अर्थासंदेह, अर्थासंदेह इत्यस्य तात्पर्यं कः वर्तते, किं वर्तते? एतस्मिन् विषये अत्र नागेशभट्टः कहते, तयोः अर्थविशेषेपि, तयोः अर्थाविशेषेपि, तयोः आशंसा संभावनयोः अर्थ अविशेषेपि विशेषेपि आलम अर्थ्यानालमर्थ्यकृतो भेदः, आलमर्थ्या अनालमर्थ्यकृतो भेदः भवति। एतस्मिन् विषये अग्रे भाष्यकारः कथयति, आचार्यप्रवृत्तिर्ज्ञाप्यते संभावनेऽपि नालमर्थ्यं गम्यते यदयं संभावने अलमिति चेत् इत्याह। अर्थात केवलं नालम अर्थः संशयमेव न गम्यते, संभावनेऽपि नालम अर्थ्यं गम्यते यदयं संभावने अलमिति चेत् इत्याह। तस्मात् सुष्ठु उच्यते नवा संभावना वैवत्वात् आशंसायाः इति यत् कथनं वर्तते तद् उचितमेव। नवा संभावना वैवत्वात् आशंसायाः एवं अर्थात यदि संभावने निश्चयेन अलम अर्थः गम्येत तदा व्यभिचाराभावात् अलमिति विशेषणं नोपादीत, अतः अलमिति यति निर्देशः वर्तते तेन तथा अत्र गन्तुं शक्यते। एवं रीत्या एतस्य सूत्रस्य विषये विचारः अत्र सञ्जातः, अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।